अहम् एकां कथां कथयामि, शृण्वन्तु। चन्द्रगुप्तः इति एकः महाराजः आसीत्। सः महाराजः मगधदेशं पालयति स्म। मगधदेशस्य राजा आसीत्। तस्य अमात्यः, चन्द्रगुप्तस्य अमात्यः चाणक्यः इति। सः बहु बुद्धिमान्, निस्पृहः च आसीत्। आशा नास्ति तस्य। यद्यपि सः महाराजस्य अमात्यः, तथापि सः सरलजीवनं यापयति स्म। सामान्यजीवनं, सरलजीवनं यापयति स्म। एकदा चन्द्रगुप्तः चाणक्यम् आह्वयति। प्रजाभ्यः दातुं कम्बलान् यच्छति। प्रजाभ्यः वितरणं करोतु इति। सः चाणक्यः तस्य गृहं नयति। कम्बलान् तस्य गृहं नयति। वस्तुतः चाणक्यः महा अमात्यः, तथापि सः सामान्यकुटीरे वासं करोति। सः कम्बलान् तस्य कुटीरं नयति। चाणक्यः गृहं नीत्वा अत्र राशिं कृतवान्। कम्बलानां राशिः अस्ति अत्र। शैत्यकालः आसीत्। सः शयनं कृतवान्। बहु शैत्यं, सः कम्पते स्म। तथापि सः कम्बलं विना शयनं कृतवान्। एकः चोरः, एषः महाधनिकः अस्ति, यथा महाराजस्य अमात्यः, अस्य गृहे बहूनि धनानि सन्ति, चोरयामः इति मित्रेण सह आगतवान्। आगत्य पश्यति, चाणक्यः निद्रां करोति। शैत्यकालः, बहु शैत्यमस्ति, कम्पते। तथापि सः पार्श्वे पश्यति, कम्बलानां राशिः अस्ति, तथापि सः न धृतवान्। एतयोः बहु आश्चर्यम् अभवत्। कम्बलानां राशिः अस्ति, चाणक्यः तथैव सुप्तवान्, पत्नी अपि तथैव सुप्तवती इति तस्य आश्चर्यम् अभवत् चोरस्य। अनन्तरं सः चोरः अन्तः गत्वा चाणक्यम् उत्थापयति। चाणक्यः उत्थाय उपविशति। भोः, किमर्थम् आगतवन्तः इति पृच्छति। अनन्तरं चोरः पृच्छति, भोः महाशय, अत्र कम्बलानां राशिः अस्ति, तथापि न धृतवान् किल? शैत्यकालः, शैत्यमस्ति, किमर्थम् एवं कृतवान्? किमर्थं न धृतवान् इति सः चोरः कुतूहलेन पृच्छति। तदा चाणक्यः एवं वदति, भोः, कम्बलानां राशिः अस्ति, राजा मदर्थं न दत्तवान्। कम्बलान् मदर्थं न दत्तवान्, प्रजाभ्यः वितरणं कर्तुं दत्तवान्। अतः अहम् एतान् कम्बलान् न धरामि इति सः वदति। चोरस्य आश्चर्यं भवति, किमर्थम् एवमस्ति इति। तदा चोरः वदति, तदा चोरः चाणक्यं पृच्छति, महाशय, भवान् कीदृशः दयालुः अथवा निस्पृहः अस्ति? वयम् इतः परं चौर्यकार्यं न कुर्मः। अतः भवतः सकाशात् वयं शिक्षितवन्तः। अतः इतः परं वयं चौर्यकार्यं न कुर्मः इति ते चौर्यकार्यं त्यक्त्वा सज्जनाः भवन्ति। तदा चोरः वदति, भोः, भवतः निस्पृहतां दृष्ट्वा अस्माकं लज्जा भवति। वयम् इतः परं चौर्यकार्यं न कुर्मः इति क्षमां याचन्ति। कथायाः अर्थः ज्ञातः वा? अहो, चाणक्यस्य निस्पृहता। अस्तु, धन्यवादः। नमो नमः।